वारास्तोत्रम्। ऋषय ऊचु जितं जितं ते जितयज्ञभावन् त्रयीतनुं त्वां परिधन्वते नमः। यद्रोमगरते सुनलयुद्वरा तस्मै नमः कारणशूकरायते। रूपं तवेतन्नु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वहि बर्हिरोम स्वाज्यं दर्शित्वं क्रमिचात्रुहोत्रं श्रुक्तुण्ड आसीस्रुव ईशनाशय। ऋणोदरे चमसा कर्णरन्ध्रे राशिस्त्रमासे ग्रसतो ग्रहास्तु ते चर्वणं ते भगवग्निहोत्रम्। दीना दीना जन्मोपसदशिरोधनं त्वं प्राणनीयो दयनीय दृष्टं जिभ्रां प्रवर्ग्यस्तव शीर्षकं कृतो सभ्यावसत्यं चितयो सवोहिते। सोमस्तु रेतसवनान्यवस्थिति संस्था विभेदास्तव देवधातव सत्राणि सर्वाणि शरीरसन्धि तं सर्वयज्ञं कृतोरिष्टिवन्दन। नमो नमस्तेऽखिलयज्ञदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्या गुरुवे नमो नमः। द्रष्टाग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूषभूधरा दयावनान्येशरतो तदा धृता मतङ्गजेन्द्रस्य सपद्रसद्मनि। त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दता धृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलन्द्रेष्य यथैव विभ्रम। संस्थापयेन जगतां स्वतस्तुषां लोकाय पत्नीमसि मातरं पिता विधेम चासि नमसा सह त्वया यस्यां स्वतेजोऽग्निनिवारणाल्वधा। कश्रद्धतीतान्यतमस्तव प्रभो रसं गताया भुवि उर्विबर्हणं न विस्मयोषो त्वयि विश्वविस्मय यो मायेदं सृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपुर्जनस्तपसत्यनिवासिनो जनाः सटाशिखो धूतशिखा शिवाम्बुबिन्दुभिर्विसृज्यमानां रसमीशपाविता सवेवत पृष्ठमतिस्तवेशते य कर्मणा पारमपारकर्मणा यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशम्। इति श्रीमद्भागवतान्तर्गतं वारास्तोत्रं सम्पूर्णम्।